ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तमा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ तन्त्रोक्तं रात्रिसूक्तं ब्रह्मोवाच संतत् श्लोक अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः। Kiran ji, you can do first, followed by Geeta ji, Krishnaswamy ji, Shanta ji, and finally Sindhura ji. तन्त्रोक्तं रात्रिसूक्तं ब्रह्मोवाच अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। अथ तन्त्रोक्तरात्रिसूक्तं ब्रह्मोवाच अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। अथ तन्त्रोक्तरात्रिसूक्तं ब्रह्मोवाच अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। अथ तन्त्रोक्तं रात्रिसूक्तं ब्रह्मोवाच अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। अथ तन्त्रोक्तं रात्रिसूक्तं ब्रह्मोवाच अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा। त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा। त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा। Yeah, Sindhura ji. Hello. Sir, we are able to hear you. Sindhura ji, did you do? Yes, Yes, Charan. yes. Oh, not Should I able do it to hear. again? Yeah. त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा। Yes. अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा।
अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वन्देवी जननी परा अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयेतद्धार्यते विश्वं त्वयेतत्सृज्यते जगत् त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतद्धार्यते त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतद्धार्यते. What sandhi is that? वृद्धि Yeah. Tvaya plus एतत् etad. Etad also. Jashtam jalam. That is Jashva sandhi 1 followed by Jashtam 2. Tvaya yes. etad dharyate. Whereas Tvaya etat srijyate. Chartvam 1. Remember, I have seen. Yes. Tvaya plus etat tvayaitat. Jashtam will apply tvayaitad. Then chartvam will apply because following is srijyate, third letter. Therefore, chartvam. Tvaya etat srijyate. Split. Tvaya etat dharyate. Okay. Okay, Shanti. So Sandhi, what we have seen, you can connect. Tvaya is by you. Aham, ava, mayam, asmat shabda, and this is Vishvat shabda. Tum, yavam, you, yam. All this important shabda. So next line. त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा त्वयेतत्पाल्यते देवी त्वयं स्यन्ते च त्वमत्स्यन्ते च सर्वदा त्वयैतत्पाल्यते देवी त्वयत्सन्ते च सर्वदा त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा त्वयेतद्धार्यते विश्वं त्वयेतत्सृजते जगत् त्वयेतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा
विसृष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने। विसृष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। विसृष्टौ विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। विसृष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने। विसृष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। तथा संहृतिरूपान्ते जगतोऽस्य च जगन्मये। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। विशिष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। जगन्मये सब शरण जी, Jaganmaya is Maya is a pratyaya. I think we have not yet seen the rule. Okay. There is one rule. Maybe we will see that later. We have not covered it. okay. Jagatamaya, na? This one? Yeah. Jagat. That's one rule. Yaraha Anunasike Anunasiko va. One rule is there. But when Mayat Pratyaya follows, then it's a must. It's a rule. We are not yet seen. We are going to see that later. Okay. Yeah. Sharan ji, Mayat is a Pratyaya. Annamaya, Pranamaya, all those Maya, Jalamaya, we say, no? So that is Mayat. So, so Mayat Pratyaya when follows, then this Anunasika, that here Nakara coming, that's a must. It's a rule. Anyway, we have not seen. We will be seeing. Don't worry. Visrishtau Srishtirupa Tvam Stitirupa Chapalane Tatha Samhritirupante Jagatosya Jaganmaye. we finished. Kiranji. अच्छा जी, We finished that. We Sharan ji. finished that. We finished that. Oh, very good. Mahavidya Mahamaya Mahamedha Mahasmriti. महाविद्या महामाया महामेधा महास्मृतिः। महाविद्या महामाया महामेधा महास्मृतिः।
महाविद्या महामाया महामेधा महास्मृतिः महाविद्या महामाया महामेधा महास्मृतिः महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी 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 महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवा महादेवी महासुरी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी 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 कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी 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 कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा
त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षण त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा त्वं श्रीस्त्वमीश्वरी त्वं हि त्वं त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा त्वं श्रीत्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च त्वं शान्तिः शान्तिरेव च शान्तिः शान्तिरेव च Visarga should be uttered. ओके Is there any specific rule, sir? This Yes. specific. Sharpare Visarjaniyaha rule is that. We'll see. We have not seen it. Okay. Sharpare Kar. Looks like Sindra ji is asking. Yes. Sharanji, can we chant in a slightly higher pitch? I think we're going lower and lower. We started at C. It's now at A sharp, I think. Okay. Shall I increase to D or something? Sorry? Shall I increase it to D? D or D sharp? Yeah, do it. Nice. Sharanji, your voice, is it okay if we raise the pitch? See, I'm not well. Somehow I'm doing it. Oh, okay. Okay. Then, But you can do it. Okay. No problem. No? Shall- Okay. We'll do it in C, maybe. D, huh? Yeah, just a minute. Yeah. You do it, but I mean, I Oh, feel very okay. weak. Okay. Oh, okay, okay, Sharanji. Sorry. लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च त्वं श्रीत्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च त्वं श्रीस्त्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च त्वं श्रीस्त्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा खड्गिनी शूलनी घोरा गदिनी चक्रिणी तथा
खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा खड्गिनी शूलिनी घोरा गतिनी चक्रिणी तथा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा शङ्खिनी चापिनी भूषुण्डी परिधायुधा शङ्खिनी चापिनी बाणभुषुण्डी परिगायुधा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा शङ्खिनी शापिनी बाणभुषुण्डी परिगायुधा युधा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्य सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुन्दरी सौम्या सौम्यतरा शेष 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 सौम्येभ्यस्त्वति सुन्दरी सौम्येभ्यः दन्तु अति सुंदरी विसर्ग becomes sakara परापराणां परमात्ममेव परमेश्वरी परापराणां परमात्ममेव परमेश्वरी परापराणां परमात्वमेव परमेश्वरी परापराणां परमात्वमेव परमेश्वरी परापराणां परमात्ममेव परमेश्वरी परापराणां परमात्ममेव परमेश्वरी सौम्य सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमात्ममेव परमेश्वरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमात्ममेव परमेश्वरी सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमात्वमेव परमेश्वरी सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी
परापराणां परमात्वमेव परमेश्वरी सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमात्वमेव परमेश्वरी सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमात्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद् वस्तु सदसद्वाखिलात्मिके यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके यच्च किञ्चित् क्वचित् वस्तु सदात्वा Charanjit, can you say that? सदसद्वाखिलात्मिके सदसद्वाखिलात्मिके यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा तस्य सर्वस्य या शक्तिस्सा त्वं किं स्यूयसे तदा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयते तदा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यच्च किञ्चित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिस्सा त्वं किं स्तूयसे तदा यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे तदा यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत् स्रष्टा जगत्पात्यत्ति यो जगत् यया त्वया जगत् सृष्टा जगत्पात्यत्ति यो जगत् यया त्वया जगत् सृष्टा जगत् पात्यति यो जगत् not सृष्टा स्रष्टा सृष्टा स्रष्टा ओके जी यया त्वया जगत् स्रष्टा जगत्पात्यत्ति यो जगत् यया त्वया जगत् सृष्टा जगत्पात्यत्ति यो जगत् यया त्वया जगत्स्रष्टा जगत्पात्यत्ति यो जगत् सोऽपि निद्रावशं नीतः खस्त्वां स्तोतुं निहेश्वरः सोऽपि निद्रावशन्निरितस्तस्त्वां स्तोतुं विहेश्वरः सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः
सोऽपि निद्रावसंनीतः कस्त्वां स्तोतुमिहेश्वरः। सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः। यया त्वया जगत्स्रष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशं नीतः स्त्वां स्तोतुमिहेश्वरः। यया त्वया जगत्सृष्टा जगत्पात्यत्ति यो जगत् सोऽपि निद्रावशन्नितः कस्त्वां स्तोतुमिहेश्वरः। यया त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः। यया त्वया जगत्स्रष्टा जगत्पात्यत्ति यो जगत् सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः। यया त्वया जगत्स्रष्टा जगत्पात्यत्ति यो जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतुमिहेश्वरः। यया त्वया जगत्स्रष्टा जगत्पात्यत्ति यो जगत् सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः। विष्णुः शरीरग्रहणमहमीशान एव च विष्णुः शरीरग्रहणमहमीशान एव च। विष्णुः शरीरग्रहणमहमीशान एव च। Sorry. विष्णुशरीरग्रहणमहमीशान एव च। ओके विष्णुशरीरग्रहणमहमीशानवे एव च। विष्णुः शरीरग्रहणमहमीशान एव च। कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत्। कारितास्ते तयोस्तस्त्वां कः स्तोतुं शक्तिमान् भवेत्। कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत्। कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत्। कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत्। कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत्। विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत्। विष्णुः शरीरग्रहणमहमीशान एव च। कारितास्ते यतोस्तस्त्वां कः स्तोतुं शक्तिमान् भवेत्। विष्णुः शरीरग्रहणम् अहमीशान एव च। कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत्। विष्णुशरीरग्रहणमहमीशान एव च। कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत्। विष्णुः शरीरग्रहणम् मीशान एव च। कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत्। विष्णुः शरीरग्रहणमहमीशान एव च। कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत्। सात्वमित्थं प्रभावै स्वैरुदारैर्देवि संस्तुता सात्वमित्वं प्रभावैस्रुदारैर्देवि संस्तुता।
सात्वमित्थं प्रभावैः स्वैरुधारे देवि संस्तुता सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता सात्वमित्थं प्रभावैश्वै उदारैर्देवि संस्तुता सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मो मोहयितो दुरादर्शावसुरौ मधुकैटभौ अयैतौ दुराधर्षा वसुरौ मधुकैटभौ मोहयैतो दुराधर्षा वसुरो मधुकैटभौ मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ मोहयैत्वौ मोहयितौ तौ सारी मोहयैत्तौ दुराधर्षा वसुरौ कैटभौ मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ सात्वमित्थं प्रभावैस्वैरुदारैर्देवि संस्तुता मोहयैतो दुरादर्शा वसुरौ मधुकैटभौ त्वमित्तं प्रभावै स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतो दुराधर्षा वसुरो मधुकैटभौ सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ सात्वमित्थं प्रभावैस्वै उदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु प्रबोधं च जगत्स्वामी नियतामच्युतो लघु प्रबोधं च जगत्स्वामी नियतामच्युतो लघु प्रबोधं च जगत्स्वामी नीयतामुच्यतो लघु प्रबोधं च जगत्स्वामी नियतामच्युतो लघु प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ Shanta ji. Oh, sorry. I thought I was okay. Otherwise, Bodhascha I don't know whether kriyatamas. network problem. I may think No. network problem. I thought I had it. Yes. I mean, okay. Mm. I thought I had unmuted, but Okay. bodhascha kriyatamasya hantumetau mahasurau. बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ
प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ Iti Ratri Suktam. Okay. So we have completed Kilaka Argala Stotram, Kavacham, starting from Kavacham. And now Tantrokta Ratri Suktam. You keep chanting whatever we have learned. Sometimes, after some time, may find difficult to read. It may appear new, completely new. So, and there are some chapters you'll find it's little difficult. The sentences, verses are very complicated. So unless we are familiar with the text, like Gita or Vishnu Sahasranam, we are familiar, much familiar, right? So like that, the familiarity should come. Otherwise, what will happen? You'll find it difficult. It appears new. So keep revising it. Then Devi Atharva Shisham. It's good to chant this also, but this is I don't see any swara in this anywhere. I don't see. Ganapati Atharva Shisha swaram is there, but Devi Atharva Shisham there is no swara. But it can be just read like that. So if you want to read like that, you can do it. Otherwise, you can skip. This is not compulsory. So, but it's good one. If the meaning wise, if you see, it's very nice. So, like in Ganapati Atharva Shisha Upanishad, so how it is said in Ganapati Atharva Shisha or Surya Upanishad. Similarly here also, everything is Devi. Aham Brahmaswarupini, from me all this Jagat has come. Shunyam cha, Anandaha, Ananandaha. It's nice to read this. See, they say if it is for moksha, even swaras are not important. Swaras are important when it comes to dharmartha, kama, purushartha. When it comes to moksha, then however we chant, it's okay. Swami Harshanandaji of Bangalore. If you have chance to listen to his chantings, Vedic chantings, you see, and they are closely associated with particularly with Chalakari brothers. I've listened to his chanting. He doesn't just chant with swaras. In fact, all the Vedic mantras, just read. I'm surprised how is that he can read. But anyway, he's a Swami. So it's a great Swami. One who has made a Hindu dictionary, spent 35 years of his life daily adding more and more words into lexicon, dictionary. Anyway, so similarly this also. I'm not saying you chant all with no swaras. That is not the intention. This I don't find it. Yes, we can read. Okay, as it is. Okay, so we will. just uh, like just like a sentence, we can read this, right? we can read Okay. because I don't see swaras anywhere. Okay. Like any other Upanishad, Mundaka Upanishad doesn't have swara. The swaras which are given in the Mantra Pushpam, we don't accept. Kata Upanishad also given swaras, we don't accept.
I don't know how they got the swara. Bhagavan only knows. But Taittiriya Upanishad, of course, swaras are there. Ishavasya Upanishad, swaras are there. Other chantable Upanishads, Mahanayana Upanishad, etc., they have got swaras. Ganapati Atharvashesha or Surya Upanishad, they have swaras. But this, don't see. Just we can read. Okay. So we'll start. Online we will do. Rest we'll do it in the next class. Shri Devyatharvashirsham Om Sarve Vai Deva Devim Upatastuhu Kasitvam Mahadeviti. श्रीदेव्य सर्वशीर्षम् ॐ सर्वे वै देवा देवीमुपस्तत्सुः काशी त्वं महादेवीति श्रीदेव्याथर्वशीर्षं Devya ॐ Atharvashirsham. Devya ओके Atharvashirsham, not Devya. श्रीदेव्य अथर्वशीर्षं ॐ सर्वे वै देवा देवीम् उपतस्थुः कासित्वं महादेवीति श्रीदेव्यथर्वशीर्षम् ॐ सर्वे वै देवा देवीमुपतस्थुः कासित्वं महादेवीति श्रीदेव्यथर्वशीर्षम् ॐ सर्वे वै देवा देवीम् उपतस्थुः कासित्वं महादेवीति श्रीदेव्यथर्वशीर्षम् ॐ सर्वे वै देवा देवीमुपतस्तुः कासित्वं महादेवीति Okay, we'll stop here. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Yadaksharapadabhrashtam Matrahinantu Yadbhavet Tatsarvam Kshamyatham Devi Prasida Parameshwari Visargavindu Matrani Padapadaksharaणि च न्यूनानि च तीर्थानि क्षमस्व परमेश्वरी ॐ तत्सत् सर्वं ब्रह्मार्पणमस्तु धन्यवादः धन्यवादः आचार्य धन्यवादः जी टेक केयर सर टेक केयर thank you सर टेक केयर धन्यवादः सर